श्री हरये नमः। गूढ़ं वसुदेव गिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गत होरातत्वो गर्गमुनिः त्वद्गृहं विभो गतवान्। नन्दोऽथ नन्दितात्मा बृन्दिष्टं मानयन् नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकधीः। यदुवंशाचार्यत्वात् सुनिभृतमिदमार्य कार्यमिति कथयन् गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामालि कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्रे तव नाम नाम रहसि विभो। कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदघकर्षित्वं वा कथय दृशिः कृष्णनाम ते व्यतनोत्। अन्याश्च नाम भेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्वाम् अप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे गुह्यति स न मायिकैः पुनः शोकैः दृह्यति यः स तु नश्येद् इत्यवदत्ते महत्त्वमृषिवर्यः। जेष्यति बहुतर दैत्यान् नेष्यति निजबन्धुलोकम् अमलपदम् श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिम् ऋषिरुचे। अमुनैव सर्वदुर्गम् तरितास्थ कृतास्थमत्र तिष्ठध्वम् हरिरेवेत्यनभिलपन् नित्यादि त्वाम् अवर्णयत् स मुनिः। गर्गेऽथ निर्गतेऽस्मिन् नन्दितनन्दादि नन्द्यमानस्त्वम् मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश। गोपिका जीवनस्मरणम् गोविन्दा गोविन्दा।